श्री गुरुभ्यो नमः। ಶ್ರೀಮನ್ನಾರಾಯಣೀಯಂ 93ನೇ ದಶಕ 24 ಮಂದಿ ಗುರುಗಳು. ಬಂಧು ಸ್ನೇಹಂ ವಿಜಹ್ಯಾಂತವಹಿ ಕರುಣಯ ತ್ವಯ್ಯುಪಾವೇಶಿತಾತ್ಮಾ ಸರ್ವಂ ತ್ಯಕ್ತ್ವಾ ಚರೇಯಂ सकलमपि जगद्वीक्ष्य मायाविलासं नानात्वाभ्रान्तिजन्यात् सति खलु गुणदोषावबोधे विधिर्वा व्यसेधो वा कथन्तौ त्वयि निहितमतेर्वीतवैषम्यबुद्धेः क्षुत्तृष्णालोपमात्रे सततकृतधियो जन्तवः सन्त्यनन्ताः तेभ्यो विज्ञानवत्वात् पुरुष इह वरस्तज्ज निर्दुर्लभैव तत्राप्यात्मात्मनः स्यात् सुहृदपि च रिपुर्यस्त्वयिन्यस्तचेताः तापोच्चित्तेरुपायं स्मरति स हि सुहृत्स्वात्मवैरीततोऽन्यः त्वत्कारुण्ये प्रवृत्ते क इव न हि गुरुर्लोकवृत्तेऽपि भूमन् सर्वाक्रान्तापि भूमिर्न हि चलति ततः सक्षमां शिक्षयेयम् गृह्णीयामीश तत्तद्विषयपरिचयेऽप्यप्रसक्तिं समीरात् व्याप्तत्वं चात्मनो मे गगनगुरुवशाद्भातु निर्लेपता च स्वच्छस्यां पावनोऽहं मधुर उदकवद्वह्निवन्मास्म गृह्णाम् सर्वान्नेनोऽपि दोषं तरुषु तमिव मां सर्वभूतेष्ववेयाम् पुष्टिर्नष्टिकलानां शशिन इव तनोर्नात्मनोऽस्तीति विद्याम् तोया दिव्यस्तमार्ताण्डवदपि च तनुष्वेकतां त्वत्प्रसादात् स्नेहाद्व्याधास्तपुत्रप्रणयमृतकपोतायितो मास्म भूवम् प्राप्तं प्राश्नन् सहेय क्षुधमपि शयुवत् सिन्धुवत् स्यामगाधः मापप्तंयोषिदादौ शिखिनिशलभवत् भृङ्गवत्सारभागी भूयासं किन्तु तद्वद्धनचनयनवशान् माहमीश प्रणेशम् मा बध्यासन्तरुण्या गज इव वशया नार्जयेयन्धनौघम् हर्तान्यस्तं हि माध्वीहर इव मृगवन्मामुहं ग्राम्यगीतैः नात्यासज्जेय भोज्ये झष इव बडिशे पिङ्गलावन्निराशः सुप्यां भर्तव्ययोगात् कुरर इव विभो सामिषोऽन्यैर्न हन्यै वर्तेय त्यक्तमानः सुखमतिशिशुवन्निस्सहायश्चरेयम् कन्याया एकशेषो वलय इव विभो वर्जितान्योन्यघोषः त्वच्चित्तो नावबुद्ध्यै परमिषु कृदिव क्ष्माभृदायानघोषम् गेहेष्वन्यप्रणीतेष्वहिरिव निवसान्युन्दुरोर्मन्दिरेषु त्वय्येव त्वत्कृतं त्वं क्षपयसि जगदित्यूर्णनाभात् प्रतीयाम्। त्वच्चिन्ता त्वत्स्वरूपं कुरुत इति दृढं शिक्षये पेशकारात्। विड्भस्मात्मा च देहो भवति गुरुवरो यो विवेकं विरक्तिं धत्ते सञ्चिन्त्यमानो मम तु बहुरुजा पीडितोऽयं विशेषात्। हि मे देहमोहं त्यज पवनपुराधीश यत्प्रेम हेतोः। गेहे वित्ते कळत्र दिशु विविशितास्त्वत्पदं विस्मरन्ति। सोऽयं वह्निषु नो वा परमिह परतः साम्प्रतं चाक्षिकर्णत्। वग्जिह्वात्या विकर्षन्त्यवशमत इतः कोऽपि न त्वत्पदाब्जे। दुर्वारो देहमोहो यदि पुनरधुना तर्हि निःशेषरोगान् हृत्वा भक्तिं दृढिष्टां कुरु तव पदपङ्केरुहे पङ्कजाक्ष। नूनं नानाभवान्ते समधिगतमिमं मुक्तिदं विप्रदेहम्। क्षुद्रेहा हन्त मामाक्षिपविषयरसे पाहि मां मारुतेश। गोपिका जीवनस्मरणं गोविन्द गोविन्द। नारायण अखिलगुरो भगवन् नमस्ते। श्रीकृष्णार्पणमस्तु।